श्रीमान वेंकटनाथार्य कविदार्य केसरी वेदांताचार्यवर्यो मे सन्निधत्तां सदा हृदि पद्मावते स्तुतिपदेन विभज्यमानं पश्यन्त्विह प्रवदन प्रवणा महान्तः मद्वाक्य संबलितमप्यजहत् स्वभावं मान्यं यतीश्वर महानस संप्रदायं पद्मावते स्तुतिपदेन विभज्यमानं पश्यन्त्विह प्रवदन प्रवणा महान्तः मद्वाक्य संबलितमप्यजहत् स्वभावं मान्यं यतीश्वर महानस संप्रदायं नित्यं श्रिया वसुधया च निषेव्यमाणं निर्व्याज निर्भर दया भरितं विभाति वेदांत वेद्यमिह वेगवते समीपे दीप प्रकाश इति दैवतम अद्वितीयं दीपस्त्वमेव जगतां दयिता रुचिस्ते दीर्घन्तमः प्रतिनिवर्त्यमिदं युवाभ्यां स्तव्यं स्तव प्रियमदः शरणोक्तिवश्यं स्तोतुं भवन्तमभिवाञ्छति जन्तुरेषः पद्माकरादुपगता परिषस्वजेत्वा वेगासरिद्विहरणा कलशाद्धिकन्या आहुस्तदा प्रभृतिदीपसमावभासम् आजानतो मरगत प्रतिमं बभुस्ते स्वामिन् गभीरसुभगं श्रमहारिपुंसां माधुर्यरम्यवनघं मणिभंगदृश्यं वेगांतरे वितनुते प्रतिबिंबशोभां लक्ष्मीसरस्सरसंजाश्रयमङ्गकन्ते आविश्य धारयसि विश्वमवुष्क्ययन्त शेषी श्रियःपतिरशेषतनुर्निदानम् इत्यादि लक्षणगणैर्पुरुषोत्तमं त्वां जानाति यो जगति सर्वविदेशगीतः विश्वं शुभाश्रयवदीश वपुस्त्वदीयं सर्वागिरस्त्वयि पतन्ति ततोऽसि सर्वः सर्वे च वेदविधयस्त्वदनुग्रहार्थाः सर्वाधिकस्त्वमिति तत्त्वविदस्तदाहुः ज्ञानं बलं नियमनक्षमताथ वीर्यं शक्तिश्च तेज इति ते गुणषड्गमाद्यं सर्वातिशायिनि हिमोपवनेश यस्मिन् अन्तर्गतो जगदिव त्वयि सद्गुणौघः दीपावभासतेजा विधिपूर्वमेतत् विश्वं विधाय निगमानपि दत्तवन्तम् शिष्यायिता शरणयन्ति मुमुक्षवस्त्वाम् आद्यं गुरुं गुरुपरम्परयाधिगम्यं सत्तास्थितिप्रयतरप्रमुखैरुपात्तं स्वार्थं सदैव भवता स्वयमेव विश्वं दीपप्रकाशतदिह त्वदवाप्तये त्वाम् अव्याजसिद्धमनपायमुपायमाहुः भोग्यं मुकुन्दगुणभेदमचेतरेषु भोक्तृत्वमात्मसु निवेश्य निजेच्छयैव पाञ्चालिकाशुकविभूषणभोगदायि सम्राडिवात्मसमया समोदसे त्वं त्वां मातरं च पितरं सहजं निवासम् सन्तः समेत्य शरणं सुहृदं गतिं च निःसेव नित्य निरवद्य सुखप्रकाशं दीपप्रकाश सविभूतिगुणं विशन्ति जन्तोरमुष्य जनने विदिशम्भुदृष्टौ रागादिनेव रजसा तमसा च योगः द्वैपायनप्रभृतयस्त्वदपेक्षितानां सत्त्वं विमुक्तिनियतं भवतीत्युषन्ति कर्मस्वनादिविषमेषु समोदयाळुः स्वेनैव कृत्तमपदेशमवेक्षमाणः स्वप्राप्तये तनुभृतां त्वरसे मुकुन्द स्वाभाविकं तव सुहृत्वमिदं गृह्णन्ति निद्रायितान् निगमवर्त्मनि पारदर्शी प्रस्थानशक्तिसहितान् प्रतिबोध्यजन्तून् जीर्णस्तनन्धय जडान्धमुखानि वास्मानि नेतुं मुकुन्दयदसे दयया सहत्वं भक्तिप्रपत्तिरथवा भगवंस्तदुक्तिः
तन्निष्ठ संश्रव इति विकल्प्यवानम् यत्किञ्चिदेकम् उपपादयता त्वयैव त्रातास्तरन्त्यवसरे भविनो भवाब्धिम् नानाविधैरकपटैरजहत्स्वभावैः अप्राकृतैर्निजविहारवशेन सिद्धैः आत्मीयरक्षणविपक्षविनाशनार्थैः संस्थापयस्य नखजन्मभिराद्यधर्मम् निम्नोन्नतानि निखिलानि पदानि गाढम् मज्जन्ति ते महिमसागरशीकरेषु नीरन्ध्रमाश्रयसि नीचजनांस्तथापि शीलेन हन्त शिशिरोपवनेश्वरत्वम् काशीविकान्धकशरासन बाणगङ्गा सम्भूतिनामकृतीव संवदनाद्युदन्तैः शोक्यम्बरीष भृगुशापमुखैश्च शम्भुम् त्वन्निघ्नमीक्षितवदामिह कशरण्यः वासौ विभुः क्व वयम् इत्युपसत्ति भीतानि जन्तून् क्षणात् त्वदनुवर्तिषि योग्ययन्ति सम्प्राप्तसद्गुरुतरोः समये दयालोः आत्मावधिर्भवति संस्कृतिरीक्षणन्ते योग्यम् यमैश्च निमयश्च निजाय चित्तम् सन्तोजितासनतया स्ववशा सुवर्गाः प्रत्याहृतेन्द्रियगणा स्थिरधारणास्त्वाम् ध्यात्वा समाधिवलेन विलोकयन्ति पद्माभिरामवदक्षिणपाणिपादम् दिव्यायुधाभरणमाल्यविलेपनम् त्वाम् योगेन नाथशुभ्रमाश्रयमात्मवन्तः सालम्बनेन परिचिन्त्यन यान्ति तृप्तिम् मानातिलङ्घिसुखभोगमहाम्बुराशौ मग्नास्त्रीसीमरहिते भवतः स्वरूपे तापत्रयेण विगतिम् न भजन्ति सन्तः संसारघर्मजनितेन समाधिमन्तः धिसंस्कृतान् विदृतामिह कर्मभेदान् शुद्धम् चिते मनसि चिन्तयताम् स्वमेकम् त्वत्कर्मसक्तमनसामपि चापरेषाम् सूते फलान्यभिमतानि भवान् प्रसन्नः उद्बाहुभावमपहाय यथैव खर्वः प्रांशम् फलम् समभियाचति योगि चिन्त्य एवम् सुदुष्करमुपाय गणम् विहाय स्थाने निवेशयति तस्य विचक्षणस्त्वाम् नित्यालसार्हमभयम् निरपेक्षमन्यैः विश्वाधिकारमखिलाभिमतप्रसूतिम् शिक्षाविशेषसुभगम् व्यवसायसिद्धाः सत्कुर्वते त्वयि मुकुन्द षडङ्गयोगम् त्वत्प्रातिकुल्यपि मुखाः स्फुरदानुकूल्याः कृत्वा पुनः कृपणताम् विगदातिशङ्काः स्वामिन् भव स्वयमुपाय इतीरयन्तः त्वय्यर्पयन्ति निजभारमपारशक्तौ अर्थान्तरेषु विमुखानधिकारहानेः श्रद्धाधनामुस्त्वदनुभूतिविलम्बभीतानि दीपप्रकाशलभसे सुचिराकृतिव न्यस्तात्मनस्तवपदे निभृतान् प्रपन्नान् मन्त्रैरनुश्रवमुखेष्वधुगम्यमानैः स्वाधिक्रियासमुचितैर्यदि वान्यवाक्यैः नाथ त्वदीयचरणौ शरणम् गतानाम् नैवायुतायुतकलाप्यपरैरवाप्या दत्ता प्रजा जनकवत्तव देशिकेन्द्रैः पत्याभिनन्द्य भवता परिणीयमानाः मध्ये सताम् महितभोगविशेषसिद्ध्यै माङ्गल्यसूत्रमिव बिभ्रति किङ्करत्वम् दिव्ये पदे नियत किङ्करताधिराज्यम् दातुम् त्वदीयदयाभिहिताभिषेकाः आदेहपादमनघाः परिचर्यया ते युञ्जानचिन्त्य युवराज्यपदम् भजन्ति त्वाम् पाञ्चरात्रियनयेन पृथग्विधेन वैघानसेन च पधा नियताधिकाराः संज्ञाविशेषनियमेन समर्चयन्तः प्रत्यानयन्ति फलवन्ति दिनानि धन्याः वर्णाश्रमादिनियतक्रमसूत्रबद्धा
भक्त्या यथार्य विनिवेशित पत्र पुष्पा माले वकाल विहिता हृदयंगमात्वा आमोदयत्यनुपराग धियां सपर्या ब्रह्मा गिरीश इतरेप्यमराययेते निद्धूयतान् निरयतुल्य फल प्रसूतीर् प्राप्तुं तवैव पद पद्मयुगं प्रतीताः पातिव्रतीं त्वैव हन्ति परावरज्ञाः नाथ त्वदिष्ट विनियोग विशेष सिद्धं शेषत्वसारमनपेक्ष निजं गुणज्ञाः भक्तेषु ते वरगुणार्णव पारतन्त्र्यात् दास्यं भजन्ति विपणि व्यवहारयोग्यं सद्भिस्त्वदेक शरणैर्नियतं सनाथाः सर्पादिवत्त्वदपराधिषु दूरयाताः धीरास्त्रिणीकृत विरिञ्चि पुरन्दराद्याः कालं क्षिपन्ति भगवन् करुणैरवन्ध्यैः वागादिकं मनसि तत्त्ववने च दीवे भूते स्वयं पुनरसौ त्वयितैः समेति साधारणोत्क्रमणकर्म समाश्रितानां यन्त्रामुकुन्द भवदैव यथार्यमादेः सव्यान्ययोरयनयोर्निशिवासरे वा सङ्कल्पितायुरवधीन् सपदे प्रपन्नान् हर्दस्वयं निजपदे विनिवेशयिष्यन् नाडीं प्रवेशयिनाथ सदाधिकां त्वम् अर्चद्दिनं विशतपक्ष उदक्प्रयाणम् संवत्सरोमृतशीतगरस्य शाङ्कः सौदामने जलपतिर्बलजित् प्रदेश इत्यादिवायिकसघोनयसि स्वकीयान् त्वच्छेषवृत्यनुगुणैर्महितैर्गुणौघैः आविर्भवत्ययुतसिद्धनिजस्वरूपे त्वल्लक्षणेषु नियतेष्व विभोगमात्रे साम्यं भजन्ति परमं भवता विमुक्ताः इत्थं त्वदेकशरणैरनघैरवाप्ये त्वत्किङ्करत्वविभवे स्पृहया पराध्यन्ने आत्मामेति भगवन् भवतैव गीतान् प्राचो निरीक्ष्य भरणीयैह त्वयाहम् पद्मामही प्रभृतिभिः परिभुक्तभूम्नः काः निरत्र मयि भक्तरिते भवत्री दूष्येत्किमङ्घ्रितटिनी तव देव सेव्या दुर्वारतर्षचवलेन शुनावलीढा सत्त्वानिनाथ विविधान् अभिसञ्जिघृक्षोः संसारनट्यरसिगस्य तवास्तु दृत्यै प्रत्यक्पराङ्मुखमतेर्समीक्ष्य गत्तुः प्राचीनसज्जनविडम्बनभूमिका मे कर्तव्यमित्यनुकलं कलयाम्यकृत्यम् स्वामिन्नकृत्यमिति कृत्यमपि त्यजामि अन्यद्व्यतिक्रमणजातमनन्तमित्थम् स्थाने दया भवतु ते मयि सार्वभूमि यं पूर्वमाश्रितजनेषु भवान् यथावत् धर्मं परं प्रणिजगौ स्वयमानुशंस्यं संस्मारितत्वमसि तस्य शरण्यभावात् नाथ त्वदात्तसमयाननुमादृशार्थम् त्राणं भवेति सकृदुक्तिसमुद्यतानां तैस्तैरसह्यवृजिनैरुदरं भरिस्ते सत्यापिताशतमगात्मज शङ्करादौ नाथक्षमान खलु जन्तुषु मद्विवर्जम् कर्मादिषु त्रिषु कथां कथमप्यजानन् कामादिमेदुरतया कलुषप्रवृत्तिः स्वाकेतसम्भवचराचरजन्तुनीत्या वीक्ष्य प्रभो विषयवासितयाप्यहन्ते ब्रह्माण्डलक्षशतकोटिगणानन्तानि एकक्षणे विपरिवर्त्य विलज्जमानाम् मत्वा पराशिमधने मधुदर्पहन्त्रीम् शक्तिम् नियुङ्क्षशरणाः गतवत्सलत्वम् आस्ताम् प्रपत्रिह देशिकसाक्षिका मे सिद्धा तदुक्तिरनघा त्वदवेक्षितार्था न्यस्तस्य पूर्वनिपुणैस्त्वयिनन्विदानीम् पूर्णे मुकुन्द पुनरुक्त उपाय एषः आस्ताम् प्रपत्यरिह देशिकसाक्षिका मे सिद्धा तदुक्तिरनघा त्वदवेक्षितार्था न्यस्तस्य पूर्वनिपुणैस्त्वयिनन्विदानीम् पूर्णे मुकुन्द पुनरुक्त उपाय एषः यद्वा मदर्थपरिचिन्तनया तवालम् संज्ञाम् प्रपन्न इति साहसिको बिभर्मे एवं स्थिते त्वदपवादनिवृत्तये माम्
पात्रीकुरुष्व भगवन् भवतः कृपायाः त्यागे गुणेश शरणागत संज्ञिनो मे ज्ञानागसोऽपि सैव परिग्रहेव किन्नाम कुत्र भवतीति कृपाधिभिश्च गूढ़ निरूपय गुणेतरतारतम्यम् स्वामी दयाजल निधिर्मधुर क्षमावान् शीलाधिगक्षितवशुचिरच्युदारः एता निहातुमनघो न किलार्हसि त्वम् विख्यातिमन्ति विरुदानि मया सहैव वेलाधनञ्जय रथादिषु वाचिकैः स्वैः आघोषिताम् अखिल जन्तु शरण्यतान्ते जानन्दशानन सदादधिगागसोऽपि पश्यामि दत्तमभयम् स्वगते त्वया मे रक्ष त्वया तव भरोऽस्म्यमित्यपूर्वान् वर्णानि मानहृदयानपि वाचयित्वा मद्दोषनिर्जितगुणो महिषी समक्षम् मा भूस्त्वदन्यैव मोघपरिश्रमस्त्वम् मुख्यम् च यत्प्रवदनम् स्वयमेव साध्यम् दातव्यमीश कृपया तदपि त्वयैव तन्मे भवच्चरणसङ्गवतीमवस्थाम् पश्यन्नुपाय फलयोरुचितम् विधेयाः अल्पास्थिरैरसुकरैरसुखावसानैः दुःखान्वितैरनुचितैरभिमानमूलैः प्रत्यक्परागनुभवैः परिघोर्नितम् माम् त्वय्येव नाथचरितार्थय निर्विभिक्षुम् तत्ताबोधशमितः प्रतिकूलवृत्त्यम् कैङ्कर्यलब्धकरणत्रयसामरस्यम् कृत्वा त्वदन्यविमुखम् कृपया स्वयम् माम् स्फातिम् दिशो प्रतिलभस्व जगज्जनन्याः इत्थम् स्तुतिप्रभृतयो यदि संवदा स्युः यद्वापराधपदवीष्वभिसंविशन्ति स्तोकानुकूल्यगणिकावशवर्तिनस्ते प्रीतिक्षमः प्रसरयो रामस्मि लक्ष्यम् स्नेहोपपन्नविषयस्मृताविशेषात् भूयः समिश्रशमनीयम् भुवि वेङ्कटेशः दिव्यां स्तुतिम् निरममीत सदाम् नियोगात् दीपप्रकाश